नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व के कई पाठों में हमने कर्तरी, कर्मणि और भावे प्रयोग के बारे में पर्याप्त जानकारी प्राप्त की है। इस पाठ में क्तः प्रत्यय के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। स्वागतं सर्वेभ्यः। पूर्वतनेषु पाठेषु वयं क्तप्रत्ययान्तानां विषये सम्यक् ज्ञानं प्राप्तवन्तः। कर्मणि भावे च क्तप्रत्ययस्य प्रयोगः भवति इति वयं सम्यक् ज्ञातवन्तः। यथा छात्रेण कार्यं कृतं। कृतम् इत्यत्र कर्मणि क्तप्रत्ययः। शिशुना शयितं। शयितम् इत्यत्र भावे क्तप्रत्ययः। एवञ्च कर्मणि भावे च क्तप्रत्ययः भवति इति वयं ज्ञातवन्तः। इदानीं स्मरणार्थं भवन्तः सर्वेपि एकम् एकं क्तप्रत्ययान्तं रूपं कर्मणि भावे वा वदन्तु। भवान् आरम्भं करोतु। गतं, पठितं, दृष्टं, हसितं, ज्ञातं, श्रुतं, चिन्तितं, उत्थितं, पतितं, धावितं, निद्रितं। क्तप्रत्ययान्तानि रूपाणि भवन्तः सर्वे सम्यगेव जानन्ति। पूर्वं यथा उक्तं कर्मणि भावे च तेषां रूपाणां प्रयोगः भवति इति निश्चितम्। इदानीं केषाञ्चित् मनसि प्रश्नः उत्पन्नः भवेत्। क्तप्रत्ययान्तस्य प्रयोगः कर्मणि भावे एव वा कर्तरि न भवति किम् इति प्रश्नः भवेत्। तदेव इदानीं विवृणोमि। किञ्चित् लिखित्वा एव प्रदर्शयामि। धातवः सन्ति इति वयं जानीमः। ते च धातवः सकर्मकाः अकर्मकाः इति द्विधा। द्विकर्मकाः अपि यद्यपि सन्ति तथापि तेपि सकर्मकाः एव। एवं सकर्मकाः अकर्मकाः इति धातवः द्विधा सन्ति। तत्र आदौ अकर्मकधातून् स्वीकुर्मः। अकर्मकधातूनां भावे क्तप्रत्ययः भवति इति वयं जानीमः एव। अकर्मकधातूनां अकर्मकधातूनां भावे क्तप्रत्यये सति रूपाणि कथं भवन्ति वयं जानीमः एव। यथा हसितं, रुदितं, शयितं, कंपितं, भूतं इत्यादीनि रूपाणि भवन्ति इति वयं जानीमः। स्मरणार्थं वदामि। वाक्ये कथं तस्य प्रयोगः क्रियते? शिशुना रुदितं, लतया कंपितं। तादृशानि वाक्यानि। द्वित्राणि वाक्यानि भवन्तः अपि वदन्तु। भवान् वदतु। सर्वे हसितं। सर्वैः हसितं। पुनः वदतु। सर्वैः हसितं। मया लज्जितं। त्वया शीघ्रम् उत्थितं। भवता कुत्र धावितं? समीचीनं। तर्हि भावे रूपाणि भवन्तः जानन्ति एव। कर्तरि अपि क्तप्रत्ययः
भवति अकर्मकधातूनाम्। अत्र पश्यन्तु, अकर्मकधातूनां भावे क्तप्रत्ययः यदा भवति रूपं कथं भवति इति ज्ञातवन्तः। वाक्यानि अपि भवन्तः उक्तवन्तः। अकर्मकधातूनां कर्तरि अपि क्तप्रत्ययः भवति। अकर्मकधातूनां कर्तरि अपि क्तप्रत्ययः भवति। तदा कथं रूपं भवति इत्युक्ते, कर्तुः यत् लिङ्गम् अस्ति तदेव क्तप्रत्ययान्तस्यापि भवति। उदाहरणद्वारा स्पष्टीकरोमि। कृष्णेन हसितम्, एतद् भवन्तः जानन्ति एव। यदा कर्तरिप्रयोगः करणीयः भवति तदा कृष्णः हसितः, वाक्यं किं भवति? कृष्णः हसितः इति वाक्यं भवति। किमर्थं हसितः इति लेखनीयम् इत्युक्ते, यतः कृष्णः इति कर्तृवाचकशब्दः पुल्लिङ्गः अस्ति, अतः क्तप्रत्ययान्तस्यापि पुल्लिङ्गरूपस्य एव प्रयोगः कर्तव्यः। अतः हसितः इति रूपं प्रयुक्तम्। अतः वाक्यं किं जातं पठन्तु। कृष्णः हसितः। अत्र यदि कर्तृवाचकशब्दः स्त्रीलिङ्गः भवति तर्हि किं भवति पश्यामः। राधा हसिता इति रूपं भवति। वाक्यं किमिति भवति? राधा हसिता। अनेनैव प्रकारेण यदि कर्तृवाचकशब्दः नपुंसकलिङ्गः भवति तर्हि अत्रापि क्तप्रत्ययान्तस्य नपुंसकलिङ्गस्य एव रूपस्य प्रयोगः करणीयः। यथा मित्रं हसितम्। किं वाक्यं भवति? मित्रं हसितम्। इदानीम् एतद्विषये वयम् एकम् अभ्यासं कुर्मः। अहम् एकं भावे क्तप्रत्ययान्तं रूपम् अत्र लिखामि। रुदित तावदेव अहं लिखितवान्, लिङ्गं न निर्दिष्टम्। इदानीम् अहं भिन्नं भिन्नं कर्तृवाचकशब्दं वदामि, तदनुसारम् अत्र लिङ्गनिर्देशं कृत्वा भवद्भिः वाक्यं वक्तव्यं। यथा शिशुः रुदितः, बाला रुदिता, एवं क्रमेण वक्तव्यं। वदन्ति वा? अस्तु, वदामः। शिशुः शिशुः रुदितः। पुनः वदन्तु, शिशुः रुदितः। बालिका बालिका रुदिता। महिला महिला रुदिता। अनुजः अनुजः रुदितः। मित्रं मित्रं रुदितम्। भावे क्तप्रत्ययान्तम् अन्यद् रूपं लिखामि।
उपविष्ट। इदानीम् अहं कर्तृवाचकं शब्दं वदामि, यथा पूर्वम् अभ्यासं कुर्मः। बालः, बालः उपविष्टः। स्थूलः, स्थूलः उपविष्टः। भगिनी, भगिनी उपविष्टा। वृद्धः, वृद्धः उपविष्टः। शिक्षकः, शिक्षकः उपविष्टः। निर्देशकः, निर्देशकः उपविष्टः। अध्यापिका, अध्यापिका उपविष्टा। नर्तकी, नर्तकी उपविष्टा। पुनः वदन्तु, नर्तकी, नर्तकी उपविष्टा। मित्रं, मित्रम् उपविष्टम्। आप जानते ही हैं कि कर्मणि प्रयोग में भी और भावे प्रयोग में भूतकाल के अर्थ में कृत प्रत्यय का प्रयोग किया जाता है। इसके अलावा अकर्मक धातुओं में कर्तरी प्रयोग में भी कृत प्रत्ययांत का प्रयोग होता है। अभी तक आपने जो उदाहरण देखा वहाँ अकर्मक धातुओं का कर्तरी कृत प्रत्यय का प्रयोग किया गया है। अहम् उपविष्टः। रक्षया कम्पितः। वृक्षः कम्पितः। कम्पितः। पुनः वदतु, रक्षः कम्पितः। कुम्भकर्णः निद्रितः। फलं पतितं। फलं पतितं। पुनः वदतु, फलं पतितम्। अधिकारी मिलितः। एषः न जागरितः। अहं हसिता। सः इतोपि न उत्थितः। सिंहः गर्जितः। सिंहः गर्जितः। वदतु, सिंहः गर्जितः। पुष्पं विकसितम्। अश्वः धावितः। अकर्मक धातुओं में कर्तरी कृत प्रत्यय लगाकर वाक्य में प्रयोग कैसे करेंगे यह अभी तक आपने देखा। समीचीनं। तर्हि वयं सम्यगेव ज्ञातवन्तः यत् अकर्मकधातूनां भावे क्तप्रत्ययः भवति, कर्तरि अपि क्तप्रत्ययः भवति इति। तर्हि सकर्मकाणां का कथा इति प्रश्नः उत्पन्नः भवेत्। सकर्मकाणां व्यवस्था एवम् अस्ति, सकर्मकाणामपि कर्मणि क्तप्रत्ययः भवति एव। यथा रामेण दृष्टं, कृष्णेन गतं, बालिकया उक्तं, नागेन्द्रेण चिन्तितम् इत्यादीनि रूपाणि भवन्ति। तद् भवन्तः जानन्ति एव। सकर्मकधातूनां कर्तरि क्तप्रत्ययः भवति वा न भवति वा इति प्रश्नः कृतः चेत् सर्वेषां न भवति, केषाञ्चिदेव भवति। ते के इति चेत् केचन गत्यर्थकाः धातवः सन्ति। के सन्ति? गत्यर्थकाः सन्ति। गत्यर्थकाः सन्ति। तर्हि गत्यर्थकः धातुः नाम कः इति चेत् गतिः, गमनम् इति अर्थः यस्य धातोः अस्ति सः धातुः गत्यर्थकः। यथा गम् धातुः, तादृशाः केचन धातवः सन्ति। अहं कांश्चित् धातून् लिखामि। यथा गम् धातुः गत्यर्थकः, एवमेव चल धातुः गत्यर्थकः,
व्रजधातुः अपि गत्यर्थकः। एवमेव भ्रम, या इत्यादयः धातवः गत्यर्थकाः। लटि किं रूपं भवति? गच्छति, चलति, व्रजति, भ्रमति, याति इत्येवं रूपाणि भवन्ति। एतेषां तन्नाम गत्यर्थकानां धातूनां कर्तरि अपि क्तप्रत्ययः भवति। तदा रूपं किं भवति? गम् धातोः गतः इति रूपं। रामः गतः, सीता वाहनं गतम्, बहु समीचीनम्। एवमेव चलधातोः चलित इति रूपं भवति। इदानीं भवन्तः चिन्तयित्वा वदन्तु, बालकः चलितः, बालिका चलिता, वाहनं चलितम्, या धातोः रूपं भवति यात इति। वाक्यानि वदन्तु। रामकृष्णः यातः, वनिता याता, मित्रं यातम्। समीचीनं। तर्हि वयं सम्यक् ज्ञातवन्तः यत् गत्यर्थकाः धातवः ये सन्ति तेषां धातूनां कर्तरि अपि क्तप्रत्ययः भवति। अन्ये ये धातवः सन्ति, गत्यर्थकभिन्नाः धातवः ये सन्ति, तेषां तु कर्मणि क्तप्रत्ययः केवलं, न तु कर्तरि क्तप्रत्ययः। एवं विवेकः। सकर्मक धातुओं में जो गत्यर्थक धातु हैं, सिर्फ उनके कर्तरी प्रयोग में भी क्त प्रत्यय होते हैं। अभी तक आपने जो उदाहरण देखा उनमें सभी धातु गत्यर्थक थे और इसलिए वहाँ कर्तर्थ में क्त प्रत्यय का प्रयोग किया गया। वयम् इदानीम् एकं सुभाषितं शृणुमः। लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत्। कश्चन जनः यत्नतः पीडयन् भवति चेत् सिकतासु तैलमपि प्राप्नुयात्।
एवमेव पिपासार्दितः जनः मृगतृष्णिकायां जलमपि पिबेत्। पर्यटन् कश्चन जनः कदाचित् शशस्यापि विषाणौ पश्येत्, परन्तु मूर्खजनस्य चित्तम् आराधयितुं केनापि न शक्यम्। सुभाषितकारः वदति, मूर्खजनस्य चित्तस्य तोषणं नाम अत्यन्तं कठिनं, प्रायः न शक्यमेव इति। सुभाषित का अर्थ, प्रयत्न करने से हम रेत से भी तेल प्राप्त कर सकते हैं, मृग तृष्णा में भी जल प्राप्त कर सकते हैं एवं खरगोश का भी विषाण देख सकते हैं, लेकिन मूर्ख व्यक्ति के चित्त को संतुष्ट करना कदापि संभव नहीं है। कश्चन मुनिः आसीत्। सः गङ्गातीरे तपः आचरति स्म। कदाचित् तस्य मनसि विचारः समुत्पन्नः, वेदाध्ययनम् अत्यन्तं कष्टकरम्, अतः अहं वेद अध्ययनं न करोमि, किन्तु मया वेदज्ञानं प्राप्तव्यं। तत् कथं तपसा प्राप्तव्यम् इति चिन्तयित्वा सः तदर्थं तपः आरब्धवान्। भगवान् इन्द्रः मुनेः आशयं ज्ञातवान्। अध्ययनेन विना वेदज्ञानं प्राप्तुं न शक्यम् इति तं ज्ञापयितुं सः इष्टवान्। तदर्थं सः वृद्धब्राह्मणवेषं धृत्वा तत्र आगतवान्। यत्र मुनिः तपः आचरति स्म तत् समीपे एव नदीतीरे उपविश्य मुष्टौ पुलिनं गृहीत्वा गङ्गाजले प्रक्षेप्तुम् उद्युक्तवान्। मुनिः तद् दृष्टवान्, तं पृष्टवान् च, भोः भवान् किमर्थम् एवं पुलिनं क्षिपति इति। तदा वृद्धः तं मुनिम् उद्दिश्य एव प्रश्नं कृतवान्, भवान् किमर्थं तपः आचरति इति। मुनिः उक्तवान्, अध्ययनेन विना एव वेदज्ञानं प्राप्तव्यमिति मम इच्छा अस्ति, तदर्थं तपः आचरामि इति। तदा वृद्धः उक्तवान्, अहं गङ्गायां सेतुनिर्माणं कर्तुमिच्छामि, तदर्थम् एवं पुलिनं प्रक्षिपामि इति। तस्य वचनं श्रुत्वा मुनिः हसन् उक्तवान्, भोः एवं पुलिनप्रक्षेपणेन गङ्गायां सेतुनिर्माणं सर्वथा न शक्यम् इति। तदा वृद्धः उक्तवान्, किमर्थं न शक्यम्? यदि अध्ययनेन विनापि वेदज्ञानं प्राप्तुं शक्यं, तर्हि किमर्थं गङ्गायाः मध्ये पुलिनप्रक्षेपणेन सेतुनिर्माणं न शक्यम् इति। वृद्धस्य वचनं श्रुतवतः मुनेः लज्जा अभवत्। सः स्वकीयं दोषं ज्ञातवान्। अध्ययनेन विना वेदज्ञानप्राप्तिः न शक्यते इति निर्णयं कृतवान्। वेदानाम् अध्ययनं कर्तुम् अन्यत् गुरुकुलं गतवान् च। कथायाः अर्थः ज्ञातः वा? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।